కార్యక్రమాన్ని ప్రారంభించవలసిందిగా కోరుతున్నాము. అలాగే గౌరవనీయ ముఖ్యమంత్రి వర్యులు శ్రీ నారా చంద్రబాబు నాయుడు గారిని ఈ పూజా కార్యక్రమంలో పాల్పంచుకోవాల్సిందిగా ప్రార్థిస్తూ ఉన్నాము. అలాగే పీఠాధిపతులందరినీ కూడా పాల్పంచుకోవాల్సిందిగా ప్రార్థిస్తున్నాము. ముందుగా ఈ శివలింగానికి అభిషేకంతో తదుపరి కార్యక్రమాలన్నీ ప్రారంభం అవుతాయి. शिवो मे अस्तु सदा शिवो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वर सदाशिवाय श्रीमन्महादेवाय नमः नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः श्रृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओम नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठितां हिरण्यपितुं मे गोपाय रसमन्नमिहाजुषे अदब्धायोऽसि ततनो हिरण्यपात्रं मधो पूर्णं दधाति मधव्यसानिधि एकदा ब्रह्मण उपारते गंगा पार्वती समेत मल्लेश्वर स्वामिने नमः नीराजनं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि नमः पार्वती पतये हर हर महादेव माता महाराज्ञी की भोला शंकर भगवान की ओम सहस्रपरमा देवी शतमूला शतांकुरा सर्वगं हरतु मे पापं दूरात् स्वप्ननाशिनी काण्डात् परोहन्ते परुषः परुषः परे येवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विलोहसि तस्यास्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे तत्पुरुषाय विद्महे महादेवाय
धीमहि तन्नो रुद्रः प्रचोदयात् ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ शिवो मे अस्तु सदा शिवो गंगा पार्वती समेत मल्लेश्वर स्वामिने नमः तव पादारविन्दयोः वेदोक्त सुवर्ण मंत्रपुष्पं समर्पयामि आत्म प्रदक्षिण नमस्कारान् समर्पयामि सकल राजोपचाराणि समर्पयामि अनया परमेश्वर प्रीत्यर्थं यथाशक्ति पूजया च भगवान् सर्वात्मकः सर्वं परमेश्वरार्पणमस्तु परमेश्वरः सुप्रीणातु अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयं पुत्रोऽयं इति माम्मत्व क्षमस्व परमेश्वर मया कृत सर्व अपराधान् क्षमस्व सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः यो वैदां ब्रह्मणो वेदा अमृतेनाहुतां पुरीम् तस्मै ब्रह्म च आयुः कीर्तिं प्रदान्तु भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविति ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवि नमस्कुर्यात् नाश्लीलं गीतये देवता एव देवताः प्रियणाति घृतेन त्वं घृतेन घृतेन त्वं तनुवस्तनुवस्त्वं घृतेन घृतेन त्वं तनुवः त्वं तनुवस्तनुवस्त्वं त्वं तनुवो वर्धयस्व वर्धयस्व तनुवस्त्वं तनुवो वर्धयस्व तनुवो वर्धयस्व वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्या सत्या वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्या वर्धयस्व सत्या सत्या वर्धयस्व वर्धयस्व सत्या सन्तु सन्तु सत्या वर्धयस्व वर्धयस्व सत्या सन्तु सत्या सन्तु सन्तु सत्या सत्या सन्तु यजमानस्य यजमानस्य सन्तु सत्या सत्या सन्तु यजमानस्य सन्तु यजमानस्य यजमानस्य सन्तु सन्तु यजमानस्य कामा कामा यजमानस्य सन्तु सन्तु यजमानस्य कामाः यजमानस्य कामाः कामा यजमानस्य यजमानस्य कामाः कामायिधि कामाः शतमानं भवति शताय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति बावुगाరు धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुष्यमारोग्यमावीथाश्चोभामानं महीयसे धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु मनोरथाः परिपूर्णा भवन्तु शरीरे संपूर्ण आरोग्यता सिद्धि द्वारा राष्ट्र सुस्थिरता पालन सिद्धि द्वारा आयुर्वर्चो यशोबल अभिवृद्धिरस्तु समस्त सन्मंगलानि भवन्तु तथास्तु